ओम सद्गुरु ज्ञानानंदगिरि स्वामी। ओम सद्गुरु ज्ञानानंदगिरि स्वामी की जय। मंदस्मितमुखाम्बोजां महनीय गुणान्नवां मधुराभाषिणं शान्तं सर्वभूतदयापरं भक्तवात्सल्यजलधिं परमानन्दविग्रहं ज्ञानानन्दं प्रपन्नो अस्मि निर्मलज्ञानसिद्धये। ओम श्री सद्गुरु ज्ञानानंदगिरि स्वामी की जय। गजेन्द्र मोक्षम् अथ तृतीयोऽध्यायः। श्रीशुकोवाच एवं व्यवस्थितो बुद्ध्या समाधाय मनोकृते सजाव परमं जाभ्यां पराग्जन् अयन् अनुशिक्षितं। गजेन्द्रोवाच ॐ नमो भगवते तस्मै एतसिदात्मकं पुरुषाय आदिबीजाय परेशाय भीतिमगे यस्मिन्निदं यतस्येदं येनेदम् इदं स्वयं यो अस्मात् परस्माच्च परः तं प्रबद्धे स्वयंभुवम् यागस्वात्मनीदं निजमयात्पीदं क्वचित् विपादं क्वचित् विरोगितम् अपि तत्तत्तृक्षाक्षुद्भयं ददीक्षते सात्ममूलो अवतु मां परात्परः। कालेन पञ्चत्वमिदेषु कृत्स्नेषु लोकेषु बालेषु सर्वहेतुषु तमस्तदा आसीत् गगनं कबीरं यस्तस्य भारे अपि विराजते विभु न यस्य देवा ऋषयः पदं विदुज्यन्त पुनर्गो अर्गति कन्दुमीरितं यदा नटस्याकृतिपि विजेष्टधो दुरध्यानुग्रमनसामवतु दिदृक्षभो यस्य पदं सुमङ्गलं विमुक्तशङ्का मुनयः सुसाधवः सरन्त्यलोकावृतम् अवर्णं वने भूतात्मभूता सुकृतसमेगति न विद्यते यस्य स जन्म कर्म वान नामरूपगुणदोष एव वा तदापि लोकाद्यसम्भवायः स्वमायिगत्तानि अनुकलां रच्यते। तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपाय रूपाय नमः आश्चर्यकर्मिणे नमात्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसस्तेजसामवे सद्वेन प्रतिलभ्याय नैष्कर्म्येन विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानज्ञानाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय आत्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियाय गुणदृष्टे सर्वप्रत्यहेतवे असदासायुक्ताय सदा भासाय ते नमः। नमो नमस्ते अखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वाकमाम्नाय महान्नवराय नमो अपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मभाय दक्षोपविस्फूजितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाश नमस्करोमि मातृप्रपन्नपशुभासविमोक्षणाय मुक्ताय भूरिकरुणाय नमो अलायय स्वांसेन सर्वदनुप्रणमनसि प्रतीत प्रत्यग्रसे भगवते भृगदे नमस्ते आत्माद्भजाप्तगृहविद्यजनेषु सग्धै दुष्प्रपन्नाय गुणशङ्कविवर्जिताय मुक्तात्मभिस्वकृतये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थमुक्तिकाम भजन्त इष्टां कदिमाप्नुवन्ते किं द्वाशिचोराध्यभिदेकमाव्ययं करोतु मे अथ प्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चदार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नः अद्यद्भुतं तच्चरितं सुमङ्गलं कायन्त आनन्दसमुद्रमग्ना तमक्षरं ब्रह्मपरं परेशम् अव्यक्तम् आध्यात्मिकयोगगम्यगम् अतीन्द्रियं सूक्ष्मविवादिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देव वेदलोका सरासर नामरूपविभेदेन पल्कव्या च कलया कृता यदार्चिषो अग्निक्स्विदीर्घवस्तयो निर्यान्ति संयान्ति असकृतस्वारोषिष तदा यतो अयं गुणः सम्प्रभगो बुद्धिर्मनः कानि शरीरसर्गः स वै न देवासुरमध्यङ्क्रे न सत्री न षण्डो न भूमान् न जन्तु नायं गुणः कर्मणः सन्नसास्तान् निषेधशेषो जयदाचशेषः जिजीविषेणागमिकामुया किं मन्दर्भगित्सावृतयो वयोन्या इच्छामि कालेन यस्य विप्लवस् तस्यात्मलोकावरणस्य मोक्षं सोऽगं विश्वसृजं विश्वम् अविश्वं विश्वभेदसं विश्वात्मनम् अजं ब्रह्मं प्रणतो अस्मि परं पदं यो करन्ति कर्माणो कृति योगविभावदे योगिनो अयं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यम् अस्य वेकशक्तित्रयाय अखिलधिगुणाय प्रपन्नबालाय दुरन्तशक्तिये गतीन्द्रियाणाम् अनवाप्यवर्धमने नायं वेद स्वात्मानं यच्चक्ध्यागं त्यागदं तं दुरत्यमाहाभ्यं भगवन्मिदो संयगं। श्रीशुकोवाच एवं गजेन्द्रम् उपवन्यति निर्विशेषं
ब्रह्मादयो विविधिलङ्कभीधाभिमाना नैदेयदोपसस्पृन्निखिलात्मकमात्मात् तत्राखिलामरमयो हरिराविराजते तं तत्त्वधार्थम् उपलभ्य जगन्निवास सोऽस्त्रं निसंज्ञ द्विजैः सकसंस्तुभद्भिः सन्धोमयेन गरुडेन समुद्यमान चक्रायुधो अव्यगमादासि यतो गजेन्द्रः सोऽहन्तः सरस्रुबलेन गृहीतार्ध दृष्ट्वा कृत्मधिकरीं क्व उपात्तचक्रं भुक्षिभ्यस्ताम्बुजकरं क्रमाकृच्छरात् नारायणो अखिलगुरो भगवन्नमस्ते नारायणो अखिलगुरो भगवन्नमस्ते तं वीक्ष भीडितमिचासकसावतीर्य चक्राघमास सरस कृपयोज्जगार गृहात् विभाडितमुखात् हरिणा गजेन्द्रं शम्भस्य यदां हरिरमुचत श्रियाणाम् इति श्रीमद्भागवते महापुराणे अष्टमस्कन्धे गजेन्द्रमोक्षणे तृतीयोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये